ॐ स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु पिबत्सवा मारुताः प्रश्नीमातरः शोभं जावानो वेदाथे भोजगमायाः अग्निजौहा मानवाः सूराजच्छासो विसवे नो देवा आवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम झाविर्जाजतराः स्थिरैरङ्गैतुष्टुभागं सस्तानो भिर्व्यासे माहि देवाहितं जदायुः सातमेन्नो सरदो अन्ति देवा जतराश्चकरा जरसन् तनो नाम पुतरासो जतरा पितरो भावन्ते मानो मतियारी रेखता आदितर्ध्योः रागितिरन्तारिक्षामादितिर्माता सा पिता शापुतराः देवा आदितेः पञ्चजना आदितर्जातामादितर्जानितवं द्यौः शान्तिरन्तारिक्षगुं शान्तेः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वानस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्मा शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधियतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरुप्रजाभ्यो भयं नः पाशुभ्यः गणानां तव गणपति गुं हवामहे प्रियाणां तव प्रियपति गुं हवामहे निधीनां तव निधिपति गुं हवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम् अम्बे अम्बे गम्बालिके नमानायाति कश्चन शास्त्रशवाकाः सुभद्रिका कान्ते लवा